श्रीमच्छङ्करभगवत्पादविरचितं श्रीमद्भगवद्गीताभाष्यम् अथ चतुर्दशोऽध्यायः। सर्वम् उत्पद्यमानं क्षेत्रक्षेत्रज्ञसंयोगात् उत्पद्यते इति उक्तम्। तत् कथम् इति तत्प्रदर्शनार्थं परं भूयः इत्यादिः अध्यायः आरभ्यते। अथवा ईश्वर परतन्त्रयोः क्षेत्रक्षेत्रज्ञयोः जगत्कारणत्वं न तु सांख्यानामिव स्वतन्त्रयोः इति एवम् अर्थम्। प्रकृतिस्तत्त्वं गुणेषु च संगः संसारकारणम् इति उक्तम्। कस्मिन् गुणे कथं संगः, के वा गुणाः, कथं वा ते बध्नन्ति इति, गुणेभ्यश्च मोक्षणं कथं स्यात्, मुक्तस्य च लक्षणं वक्तव्यम् इत्येवम् अर्थं च भगवानुवाच। परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम्, यज्ञात्वा मुनयः सर्वे परां सिद्धिं यतो गताः। परं ज्ञानम् इति व्यवहितेन सम्बन्धः भूयः पुनः पूर्वेषु सर्वेषु अध्यायेषु असकृत् उक्तमपि प्रवक्ष्यामि। तच्च परं परवस्तुविषयत्वात्। किं तत् ज्ञानं सर्वेषां ज्ञानानाम् उत्तमम् उत्तमफलत्वात्। ज्ञानानाम् इति न अमानित्वादीनाम्। किं तर्हि यज्ञानि ज्ञेयवस्तुविषयाणाम् इति। तानि न मोक्षाय, इदं तु मोक्षाय इति परोत्तमशब्दाभ्यां स्तौति श्रोतृबुद्धिरुच्युत्पादनार्थम्। यत् ज्ञात्वा यत् ज्ञानं ज्ञात्वा प्राप्य मुनयः सन्यासिनः मननशीलाः सर्वे परां सिद्धिं मोक्षाख्याम् इतः अस्मात् देहबन्धनात् ऊर्ध्वं गताः प्राप्ताः। अस्याश्च सिद्धेः ऐकान्तिकत्वं दर्शयति। इदं ज्ञानम् उपाश्रित्य मम साधर्मम् आगताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। इदं ज्ञानं यथोक्तम् उपाश्रित्य ज्ञानसाधनम् अनुष्ठाय इति एतत् मम परमेश्वरस्य साधर्म्यं मत्स्वरूपताम् आगताः प्राप्ताः इत्यर्थः। न तु समानधर्मता साधर्म्यम् क्षेत्रज्ञेश्वरयोः भेदानभ्युपगमात् गीताशास्त्रे। फलवादश्च अयं स्तुत्यर्थम् उच्यते। सर्गे अपि सृष्टिकाले अपि न उपजायन्ते न उत्पद्यन्ते, प्रलये ब्रह्मणो अपि विनाशकाले न व्यथन्ति च व्यथां न आपद्यन्ते न च्यवन्ति इति अर्थः। क्षेत्रक्षेत्रज्ञसंयोगः ईदृशः भूतकारणम् इत्याह। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत। मम स्वभूता मदीया माया त्रिगुणात्मिका प्रकृतिः योनिः सर्वभूतानां कारणम्। सर्वकार्येभ्यो महत्वात् भरणाच्च स्वविकाराणां महत् ब्रह्म इति योनिरेव विशिष्यते। तस्मिन् महति ब्रह्मणि योनौ गर्भं हिरण्यगर्भस्य जन्मनः बीजं सर्वभूतजन्मकारणं बीजं दधामि निक्षिपामि। क्षेत्रक्षेत्रज्ञप्रकृतिद्वयशक्तिमान् ईश्वरः अहम्। अविद्याकामकर्म उपाधिस्वरूपानुविधायिनं क्षेत्रज्ञं क्षेत्रेण संयोजयामि इति अर्थः।
संभवः उत्पत्तिः सर्वभूतानां हिरण्यगर्भोत्पत्तिद्वारेण ततः तस्मात् गर्भाधानात् भवति। हे भारत, सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता। देव पितृ मनुष्य पशु मृगादि सर्वयोनिषु कौन्तेय मूर्तयः देह संस्थान लक्षणाः मूर्छितांगावयवाः मूर्तयः सम्भवन्ति याः तासां मूर्तीनां ब्रह्म महत् सर्वावस्थं योनिः कारणम् अहम् ईश्वरः बीजप्रदः गर्भाधानस्य कर्ता पिता। के गुणाः कथं बध्नन्ति इति उच्यते। सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। सत्वं रजः तमः इति एवं नामानः। गुणाः इति पारिभाषिकः शब्दः, न रूपादिवत् द्रव्याश्रिताः गुणाः। न च गुणगुणिनोः अन्यत्वम् अत्र विवक्षितम्। तस्मात् गुणा इव नित्यपरतन्त्राः क्षेत्रज्ञं प्रति अविद्यात्मकत्वात् क्षेत्रज्ञं निबध्नन्ति इव। तम् आस्पदीकृत्य आत्मानं प्रतिलभन्ते इति निबध्नन्ति इति उच्यते। ते च प्रकृतिसम्भवाः भगवन्मायासम्भवाः निबध्नन्ति इव। हे महाबाहो, महान्तौ समर्थतरौ आजानुप्रलम्बौ बाहु यस्य सः महाबाहुः। हे महाबाहो, देहे शरीरे देहिनं देहवन्तम् अव्ययम् अव्ययत्वं च उक्तम् अनादित्वात् इत्यादि श्लोकेन। ननु देही न लिप्यते इत्युक्तम्। तत् कथम् इह निबध्नन्ति इति अन्यथा उच्यते। परिरुतम् अस्माभिः इव शब्देन निबध्नन्ति इव इति। तत्र सत्त्वादीनां सत्त्वस्य एव तावत् लक्षणम् उच्यते। तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन चानघ। निर्मलत्वात् स्फटिकमणिरिव प्रकाशकम् अनामयम् निरुपद्रवं सत्त्वं तन्निबध्नाति। कथम्? सुखसंगेन सुखी अहम् इति विषयभूतस्य सुखस्य विषयिणी आत्मनि संश्लेष आपादनं मृषैव सुखे संजनम् इति। सैषा अविद्या। न हि विषयधर्मः विषयिणः भवति। इच्छादि च धृत्यन्तं क्षेत्रस्यैव विषयस्य धर्मः इति उक्तं भगवता। अतः अविद्यया एव स्वकीयधर्मभूतया विषयविषय्यविवेकलक्षणया अस्वात्मभूते सुखे संजयति इव। आसक्तम् इव करोति, असंगं सक्तम् इव करोति, असुखिनं सुखिनम् इव। तथा ज्ञानसंगेन च ज्ञानम् इति सुखसाहचर्यात् क्षेत्रस्यैव विषयस्य अंतःकरणस्य धर्मः न आत्मनः आत्मधर्मत्वे संगानुपपत्तेः बन्धानुपपत्तेश्च। सुखे इव ज्ञानादौ संगः मन्तव्यः। हे अनघ अव्यसन। रजो रागात्मकं विद्धि तृष्णासंगसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनम्। रजः रागात्मकं रंजनात् रागः गैरिकादि वत् रागात्मकं विद्धि जानीहि। तृष्णासंगसमुद्भवं तृष्णा अप्राप्ताभिलाषः।
आसंगः प्राप्ते विषये मनसः प्रीतिलक्षणः संश्लेषः तृष्णासंगयोः समुद्भवम् तृष्णासंगसमुद्भवम् तन्निबध्नाति तत् रजः निबध्नाति कौन्तेय कर्मसंगेन दृष्ट अदृष्टार्थेषु कर्मसु संजनं तत्परता कर्मसंगः तेन निबध्नाति रजः देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत तमः तृतीयः गुणः अज्ञानजम् अज्ञानात् जातम् अज्ञानजम् विद्धि मोहनं मोहकरम् अविवेककरं सर्वदेहिनां सर्वेषां देहवताम् प्रमादालस्य निद्राभिः प्रमादस्य आलस्यञ्च निद्रा च प्रमादालस्य निद्राः ताभिः प्रमादालस्य निद्राभिः तत् तमः निबध्नाति भारत पुनः गुणानां व्यापारः संक्षेपतः उच्यते सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे संजयत्युत सत्वं सुखे संजयति संश्लेषयति रजः कर्मणि हे भारत संजयति इति अनुवर्तते ज्ञानं सत्वकृतं विवेकम् आवृत्य आच्छाद्य तु तमः स्वेन आवरणात्मना प्रमादे संजयति उत प्रमादः नाम प्राप्तकर्तव्याकरणम् उक्तं कार्यं कदा कुर्वन्ति गुणा इति उच्यते रजस्तमश्चाविभूय सत्वं भवति भारत रजस्सत्वं तमश्चैव तमस्सत्वं रजस्तथा रजः तमश्च उभावपि अभिभूय सत्वं भवति उद्भवति वर्धते यदा तदा लब्धात्मकं सत्वं स्वकार्यं ज्ञानसुखादि आरभते हे भारत तथा रजोगुणः सत्वं तमश्च एव उभावपि अभिभूय वर्धते यदा तदा कर्म कृष्यादि स्वकार्यम् आरभते तम आख्यो गुणः सत्वं रजश्च उभावपि अभिभूय तथैव वर्धते यदा तदा ज्ञानावरणादि स्वकार्यम् आरभते यदा यो गुणः उद्भूतः भवति तदा तस्य किं लिङ्गम् इति उच्यते सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युत सर्वद्वारेषु आत्मनः उपलब्धिद्वाराणि श्रोत्रादीनि सर्वाणि करणानि तेषु सर्वद्वारेषु अन्तःकरणस्य बुद्धेः वृत्तिः प्रकाशः देहे अस्मिन् उपजायते तदेव ज्ञानम् यदा एवं प्रकाशः ज्ञानाख्यः उपजायते तदा ज्ञानप्रकाशेन लिङ्गेन विद्यात् विवृद्धम् उद्भूतं सत्वम् इति उत अपि रजसः उद्भूतस्य इदं चिह्नम् लोभः प्रवृत्तिरारम्भः कर्मणाम् अशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ लोभः परिद्रव्यादित्सा प्रवृत्तिः प्रवर्तनं सामान्यचेष्टा आरम्भः कस्य कर्मणाम् अशमः अनुपशमः हर्ष रागादि प्रवृत्तिः स्पृहा सर्वसामान्यवस्तुविषया तृष्णा रजसी गुणे विवृद्धे एतानि लिङ्गानि जायन्ते हे भरतर्षभ अप्रकाशो अप्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन अप्रकाशः अविवेकः अत्यन्तम् अप्रवृत्तिश्च प्रवृत्ति अभावः तत्कार्यं प्रमादो मोह एव च अविवेकः मूढता इत्यर्थः
तमसि गुणे विवृद्धे एतानि लिंगानि जायन्ते हे कुरुनन्दन। मरणद्वारेणापि यत् फलं प्राप्यते तदपि संगरागरहेतुकं सर्वं गौणम् एव इति दर्शयन् आह। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते। यदा सत्त्वे प्रवृद्धे उद्भूते तु प्रलयं मरणं याति प्रतिपद्यते देहभृत् आत्मा तदा उत्तमविदान् महदादितत्त्वविदाम् इति एतत् लोकान् अमलान् मलरहितान् प्रतिपद्यते प्राप्नोति इत्येतत्। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। रजसि गुणे विवृद्धे प्रलयं मरणं गत्वा प्राप्य कर्मसङ्गिषु कर्मासक्तियुक्तेषु मनुष्येषु जायते। तथा तद्वद् एव प्रलीनः मृतः तमसि विवृद्धे मूढयोनिषु पश्वादियोनिषु जायते। अतीतश्लोकार्थस्यैव संक्षेपः उच्यते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। कर्मणः सुकृतस्य सात्विकस्य इति अर्थः। आहुः शिष्टाः सात्विकम् एव निर्मलं फलम् इति। रजसस्तु फलं दुःखम् राजसस्य कर्मणः इत्यर्थः। कर्माधिकारात् फलम् अपि दुःखमेव कारण अनुरूप्यात् राजसम् एव। तथा अज्ञानं तमसः तामसस्य कर्मणः अधर्मस्य पूर्ववत्। किंच गुणेभ्यो भवति सत्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च। सत्वात् लब्धात्मकात् संजायते समुत्पद्यते ज्ञानं रजसो लोभ एव च प्रमादमोहौ च उभौ तमसो भवतः अज्ञानम् एव च भवति। किंच ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तस्था अधो गच्छन्ति तामसाः। ऊर्ध्वं गच्छन्ति देवलोकादिषु उत्पद्यन्ते सत्त्वस्थाः सत्त्वगुणवृत्तस्थाः। मध्ये तिष्ठन्ति मनुष्येषु उत्पद्यन्ते राजसाः जघन्यगुणवृत्तस्थाः। जघन्यश्च असौ गुणश्च जघन्यगुणः तमः तस्य वृत्तं निद्रालस्यादि। तस्मिन् स्थिताः जघन्यगुणवृत्तस्थाः मूढाः अधः गच्छन्ति पश्वादिषु उत्पद्यन्ते तामसाः। पुरुषस्य प्रकृतिस्थत्वरूपेण मिथ्याज्ञानेन युक्तस्य भोग्येषु गुणेषु सुखदुःखमोहात्मकेषु सुखी दुःखी मूढः अहम् अस्मि इति एवं रूपः यः संगः तत्कारणं पुरुषस्य सद् असद् योनि जन्म प्राप्तिलक्षणस्य संसारस्य इति समासेन पूर्वाध्याये यत् उक्तं तत् इह सत्वं रजस्तम इति गुणाः प्रकृतिसंभवाः इति आरभ्य गुणस्वरूपं गुणवृत्तं स्ववृत्तेन च गुणानां बन्धकत्वं गुणवृत्तनिबद्धस्य च पुरुषस्य या गतिः इत्येतत् सर्वं मिथ्याज्ञानमूलं बन्धकारणं विस्तरेण उक्त्वा अधुना सम्यक् दर्शनान् मोक्षो वक्तव्यः इति अत आह भगवान्। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। न अन्यं कार्यकरणविषयाकारपरिणतेभ्यः गुणेभ्यः कर्तारं अन्यं यदा द्रष्टा विद्वान् सन् स न अनुपश्यति
गुणा एव सर्वावस्थाः सर्वकर्मणां कर्तारः इत्येवं पश्यति। गुणेभ्यश्च परं अपारसाक्षिभूतं वेत्ति मद्भावं मम भावं सः द्रष्टा अधिगच्छति। कथम् अधिगच्छति इति उच्यते। गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तोऽमृतमश्नुते। गुणान् एतान् यथोक्तान् अतीत्य जीवन्नेव अतिक्रम्य मायोपाधिभूतान् त्रीन् देही देहसमुद्भवान् देहोत्पत्ति बीजभूतान् जन्म मृत्यु जरा दुःखैः जन्म च मृत्युश्च जरा च दुःखानि च जन्म मृत्यु जरा दुःखानि तैः जीवन्नेव विमुक्तः सन् विद्वान् अमृतम् अश्नुते एवं मद्भावम् अधिगच्छति इत्यर्थः। जीवन्नेव गुणान् अतीत्य अमृतम् अश्नुते इति प्रश्नबीजं प्रतिलभ्य अर्जुन उवाच। कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् स्त्रीन् गुणान् अतिवर्तते। कैः लिङ्गैः चिन्नैः त्रीन् एतान् व्याख्यातान् गुणान् अतीतः अतिक्रान्तः भवति प्रभो किम् आचारः कः अस्य आचारः इति किम् आचारः कथं केन च प्रकारेण एतान् त्रीन् गुणान् अतिवर्तते अतीत्य वर्तते। गुणातीतस्य लक्षणं गुणातीतत्वोपायं च अर्जुनेन पृष्टः। अस्मिन् श्लोके प्रश्नद्वयार्थं प्रतिवचनं भगवान् उवाच। यत् तावत् कैः लिङ्गैः युक्तो गुणातीतो भवति इति तत् शृणु। श्रीभगवानुवाच। प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति। प्रकाशञ्च सत्त्वकार्यं प्रवृत्तिं च रजःकार्यं मोहमेव च तमःकार्यम् इति एतानि न द्वेष्टि सम्प्रवृत्तानि सम्यग् विषयभावेन उद्भूतानि। मम तामसः प्रत्ययो जातः तेन अहं मूढः तथा राजसी प्रवृत्तिः मम उत्पन्ना दुःखात्मिका तेन अहं रजसा प्रवर्तितः प्रचलितः स्वरूपात्। कष्टं मम वर्तते यः अयं मत्स्वरूपावस्थानात् भ्रंशः। तथा सात्विको गुणः प्रकाशात्मा मां विवेकित्वम् आपादयन् सुखे च संजयन् बध्नाति इति तानि द्वेष्टि असम्यग् दर्शित्वेन। तत् एवं गुणातीतो न द्वेष्टि सम्प्रवृत्तानि। यथा च सात्विकादिपुरुषः सत्त्वादिकार्याणि आत्मानं प्रतिप्रकाश्य निवृत्तानि काङ्क्षति न तथा गुणातीतो निवृत्तानि काङ्क्षति इत्यर्थः। एतत् न परप्रत्यक्षं लिङ्गम् किन्तर्हि स्वात्मप्रत्यक्षत्वात् आत्मार्थम् एव एतत् लक्षणम्। न हि स्वात्मविषयं द्वेषम् आकाङ्क्षां वा परः पश्यति। अथ इदानीं गुणातीतः किमाचारः इति प्रश्नस्य प्रतिवचनम् आह। उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते। उदासीनवत् यथा उदासीनः न कस्यचित् पक्षं भजते तथा अयं गुणातीतत्व उपायमार्गे अवस्थितः आसीनः आत्मवित् गुणैः यः सन्न्यासी न विचाल्यते विवेकदर्शन अवस्थातः। तद् एतत् स्फुटीकरोति। गुणाः कार्यकरण विषय आकारपरिणताः अन्योन्यस्मिन् वर्तन्ते इति यः अवतिष्ठति। छन्दो भंग भयात्
परस्मैपदप्रयोगः। यः अनुतिष्ठति इति वा पाठान्तरम्। न इङ्गते न चलति स्वरूपावस्थ एव भवति इत्यर्थः। किञ्च समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्थितिः। समदुःखसुखः समे दुःखसुखे यस्य सः समदुःखसुखः स्वस्थः स्वे आत्मनि स्थितः प्रसन्नः। समलोष्टाश्मकाञ्चनः लोष्टञ्च अश्मा च काञ्चनञ्च लोष्टाश्मकाञ्चनानि समानि यस्य सः समलोष्टाश्मकाञ्चनः। तुल्यप्रियाप्रियः प्रियञ्च अप्रियञ्च प्रियाप्रिये तुल्ये समे यस्य सोऽयं तुल्यप्रियाप्रियः। धीरः धीमान् तुल्यनिन्दात्मसंस्तुतिः निन्दा च आत्मसंस्तुतिश्च निन्दात्मसंस्तुति। तुल्ये निन्दात्मसंस्तुति यस्य यतेः सः तुल्यनिन्दात्मसंस्तुतिः। किञ्च मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते। मानापमानयोः तुल्यः समः निर्विकारः। तुल्यः मित्रारिपक्षयोः यद्यपि उदासीना भवन्ति केचित् स्वाभिप्रायेण तथा पराभिप्रायेण मित्रारिपक्षयोरिव भवन्ति इति। तुल्यो मित्रारिपक्षयोः इत्याह। सर्वारम्भपरित्यागी दृष्ट अदृष्टार्थानि कर्माणि आरभ्यन्ते इति आरम्भाः। सर्वान् आरम्भान् परित्यक्तुं शीलम् अस्य इति सर्वारम्भपरित्यागी। देहधारणमात्रनिमित्तव्यतिरेकेण सर्वकर्मपरित्यागी इत्यर्थः। गुणातीतः सः उच्यते। उदासीनवत् इत्यादि गुणातीतः स उच्यते इति एतद् अन्तम् उक्तं यावत् यत्नसाध्यं तावत् सन्न्यासिनः अनुष्ठेयं गुणातीतत्वसाधनं मुमुक्षोः। स्थिरीभूतं तु स्वसंवेद्यं सत् गुणातीतस्य यतेः लक्षणं भवति इति। अधुना कथञ्च त्रीन् गुणान् अतिवर्तते इति अस्य प्रश्नस्य प्रतिवचनम् आह। माञ्च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते। मां च ईश्वरं नारायणं सर्वभूतहृदयाश्रितं यो यतिः कर्मी वा अव्यभिचारेण न कदाचित् यो व्यभिचरति भक्तियोगेन भजनं भक्तिः सैव योगः। तेन भक्तियोगेन सेवते। सः गुणान् समतीत्य एतान् यथोक्तान् ब्रह्मभूयाय भवनं भूयः ब्रह्मभूयाय ब्रह्मभवनाय मोक्षाय कल्पते समर्थो भवति इति अर्थः। कुत एतदिति उच्यते। ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम 14. ब्रह्मणः परमात्मनः हि यस्मात् प्रतिष्ठा अहं प्रतिष्ठति अस्मिन् इति प्रतिष्ठा अहं प्रत्यगात्मा। कीदृशस्य ब्रह्मणः अमृतस्य अविनाशिनः अव्ययस्य अविकारिणः शाश्वतस्य च नित्यस्य धर्मस्य धर्मज्ञानस्य ज्ञानयोगधर्मप्राप्यस्य सुखस्य आनन्दरूपस्य ऐकान्तिकस्य अव्यभिचारिणः अमृतादिस्वभावस्य परमानन्दरूपस्य परमात्मनः प्रत्यगात्मा प्रतिष्ठा
सम्यक् ज्ञानेन परमात्मतया निश्चीयते। तदेतत् ब्रह्मभूयाय कल्पते इति उक्तम्। यया च ईश्वरशक्त्या भक्तानुग्रहादिप्रयोजनाय ब्रह्म प्रतिष्ठते प्रवर्तते सा शक्तिः ब्रह्मैव अहम् शक्तिशक्तिमतोः अनन्यत्वात् इति अभिप्रायः। अथवा ब्रह्मशब्दवाच्यत्वात् सविकल्पकम् ब्रह्म, तस्य ब्रह्मणो निर्विकल्पकः अहम् एव न अन्यः प्रतिष्ठा आश्रयः। किं विशिष्टस्य अमृतस्य अमरणधर्मकस्य अव्ययस्य व्ययरहितस्य किंच शाश्वतस्य च नित्यस्य धर्मस्य ज्ञाननिष्ठालक्षणस्य सुखस्य तज्जनितस्य ऐकान्तिकस्य एकान्तनियतस्य च प्रतिष्ठा अहम् इति वर्तते। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीमद्भगवद्गीताभाष्ये 14. अध्यायः।